श्री परमेश्वरं दृश्य श्री परमेश्वर प्रीत्यर्थं धर्मपत्नी समेतः भक्ताशिवोदस्याधिपत्याः रमादेवी रमभक्त्याः आयुष्यभिर्भ्यर्थं सुखदापत्य सिद्ध्यर्थं अन्योन्यता सुखजीवन सिद्ध्यर्थं श्रीमान्नो यजमानस्य कुमारस्य चक्रधर नमः श्रीमान चक्रधर नमः आयुष्यभिर्भ्यर्थं श्रीमान कुमारस्य तुलसीधर नमः श्रीमान काशीगोत्रस्य चिरंजीव तुलसीधर नमः आयुष्यभिर्भ्यर्थं श्री भास्कर विद्यानिकेतन विद्या संस्थाभिवृद्ध्यर्थं व्यापार श्री विद्या संस्था स्थले श्री महासरस्वती देवता आस्थैर्य नित्य निवास सिद्ध्यर्थं लक्ष्मी कटाक्ष सिद्ध्यर्थं वृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ प्राण प्रतिष्ठापन मुहूर्त सुमुहूर्तो अस्तु पुष्पार्थ पूज्यस्तु श्री मंडपस्पदामदेभ्यो सर्वेभ्यो देवताभ्यो नमः स्थिरो भव वरदो भव सुप्रसन्नो भव स्थिरासनं कुरु श्री मंडपस्पदामदेभ्यो सर्वेभ्यो देवताभ्यो नमः ध्यायामि आवाहयामि नवरत्नकृत सिंहासनार्थं पुष्पं समर्पयामि కొద్దిగా పుష్పంతోని రెండు కలశల దగ్గర కూడా నీళ్ళు చల్లండి पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि स्मरामि श्रीमन्नारायण पुष्पान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनमो आयतनवान् भवति यो अग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनमो आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनमो आयतनवान् भवति यो वायुरायतनं वेद आयतनवान् भवति आपो वै वायुरायतनमो आयतनवान् भवति यो मुष्यलपद आयतनं वेद आयतनवान् भवति आपो वा अमुष्यलपद आयतनमो आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनमो आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणाम् आयतनं वेद आयतनवान् भवति आपो वै नक्षत्राणाम् आयतनवान् भवति य एवं भवति आपो वै संवत्सरस्य आयतनवान् भवति य एवं वेद यो सुनामं प्रतिष्ठितां वेद प्रत्येव तिष्ठति किन्तद्विष्णोर्बलबाहुः कादीप्तिं परायणम् एको यद्धारयद्देवः रेजति रोदसी उभे माताद्विष्णोर्बलबाहुः अक्षराद्दीप्तिर्जगते त्रिपदाद्धारयद्देवः यद्विष्णोरेकोत्तमम् आदनुष्व यजमानस्य उपादनक्षयद्वारा श्री परमेश्वरं उद्दिश्य श्री परमेश्वर प्रीत्यर्थं शुभे शोभने मुहूर्ते श्री महाविष्णोरग्नेय प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपाध्ये श्वेतवराहमुखे दैवस्वतन्त्रे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे अस्मिन् वर्तमान व्यवहारिकचान्द्रमाणेन श्री शोभकृतनाम संवत्सरे उत्तरायणे शिशिर ऋतौ माघमासे शुक्लपक्षे पञ्चम्यां